ओके। संस्कृतभाषाप्रवेशगीतामृतवर्धनं सप्तमोऽध्यायः कक्षायां स्वागतम्। Start with the प्रार्थना। वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। शुभारम्भः। Anybody would like to chant Shubharambha? Yes, Yes, Mahodaya. Maharaj. Who shall Veerbala chant? Veerbala ho Okay. ja bagini. Om Sahana Vavatu Sahanau Bhunaktu Saha Viryam Karavavahai Tejasvinavadhitamastu ma Vidvishavahai. Om Shanti Shanti Shanti. धन्यवादः। Thank you. Mala Sampath Bhake. Yes. ॐ श्री परमात्मने नमः। अथ शब्दमोऽध्यायः ज्ञानविज्ञानयोगः। श्रीभगवानुवाच मय्यासक्तमनः पार्थ योगैर्युञ्जन्मदाश्रयः असंशयं समग्रं मां यदा ज्ञायसि तच्छृणु। ज्ञानं सविज्ञानम् इदौ वक्ष्याम्यशेषतः यज्ञात्वानेकभूयोऽन्यत् ज्ञानगम्यमवशिष्यते। भगिनी ज्ञास्यसि यथा ज्ञास्यसि तच्छृणु। यथा न्यायसि तच्छृणु। ज्ञास्यसि, there is a yakara over there. ज्ञास्यसि. Okay. And Okay. sa asamshayam, your sas must be when you say sa, your tongue must touch the upper part. Sha is different. Sa is asamshayam. Astu. Yes. Shall I repeat? Repeat once, please. Shall I repeat again, sir? Ha. Only repeat this thing asamshayam and then nyasyasi. असंशयं समग्रं मां यदा न्यायसि न्यास्यसि हा यदा न्यास्यसि तच्छृणु। हा अस्तु धन्यवादः। धन्यवादः। Jayanti Nagarajan Bhagini. आं भगिनि। Third one, okay. मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये
यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः Very good, Bhagini. Next one, please. भूमि भूमिरापो नलो वायुः कं मनो बुद्धिरेव च अहङ्कार इति यं मे भिन्ना प्रकृतिरष्टधा भिन्ना प्रकृतिरष्टधा Very good. निर्मला नटराजन भगिनी धन्यवाद अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूता महाबाहो यहेतन्तारये जगत् एतद्यो 1 minute, Bhagini. uh, Prakritiu vidhi. Because there is a vakara after an प्रकृत्यु Ha. ओके And मम yayedan dharyate jagat. यगेदन् न Ha. ओके shall I chant once again? Ha. You chant that part once again. Okay. जीवभूतं महाबाहो यहेतन्तारयते जगत् Dharyate jagat. Ra, don't pronounce it completely. Half. धार्यते ओके Ha. Okay. जीवभूतं महाबाहो यहेतन्तार्यते जगत् Ha. Jiva bhutam. ओके जीवभूतां महाबाहो यहेतन्तार्यते जगत् Ha. एतद्योनीनि भूतानि सर्वाण्युपधारय अहं कृष्णस्य जगतः प्रभव प्रलयस्तथा Sarvani tyupadharaya. एतद्योनीनि भूतानि सर्वाणीत्युपधारय Ha. अहं कृष्णस्य जगतः प्रभव प्रलयस्तदा Ahang. अहं ओके Should not come. Sound must come. Ahang kritsnasya jagatah. कृष्णस्य ओके ओके Next. महोदय धन्यवादः. धन्यवादः सावित्री कृष्णन भगिनी मत्तः परतरन्नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु सप्तः खे पौरुषनृषु Very good, Bhagini. Thank you, Mom. रंजनी रमेश भगिनी पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम् अस्तु भगिनि, धन्यवादः. पद्मा कृष्णन भगिनी यस् महोदय बलं बलवताञ्चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभः सॉरी हाँ. तर्षभ हाँ Bharshava and Kamaraga Vivarjitam. Kamaraga does not come. ओके ओके कामरागविवर्जितम् हाँ.
ये चैव सात्विकाः भावाः राजसास्तामसाश्च ये मत्थ एवेति तान् वृद्धि न त्वहं तेषु ते मयि हाँ, ते मयि small te mai, and Hmm. over here, it is not tan vriddhi, it is tan vidhi. तान् विद्धि ओके हाँ, ओके matta मत्त evet. एवेति तान् विद्धि हाँ, न त्वहं तेषु ते मयि हाँ, अस्तु. थैंक यू महोदय वीर वीरपाला भगिनी. यस् भगिनि. त्रिभिर्गुण्मयैर्भावैः एभिः सर्वमिदं जगत् मोहितन्नाभिजानाति मामेभ्यः परमव्ययम्. दैवी भगिनी, हेषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतान्तरन्ति ते. in the previous shloka, guna na must be complete. Which one? Previous shloka, first pada. त्रिभिर्गुणमयै. हाँ, This one? guna was not complete. Good I heard, so guna. त्रिभिर्गुणमयैर्भावैः एभिः सर्वमिदं जगत्. Samyak भगिनी, samyak. Correct? Yes, yes. Thank you. धन्यवादः. My turn, Mahodaya. आं भगिनि. न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमाः माययापहृतज्ञानाः आसुरं भावमाश्रिताः. चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ. This is a very special shloka. Yes, we'll go for the next one. माला संपत् भगिनी. येषां नित्ययुक्तः एकभक्तिर्विशिष्यते प्रियोगी ज्ञानिनोत्यर्थम् अगं ससमप्रियः उदारः One minute, भगिनी. 1 minute. सर्वैते ज्ञानी तात्मैव मे मतम् आस्तितः सगियुक्तात्मा मामेवानुत्तमां गतिम्. Here, priyohig, there is an ig sound. That is, advitvam comes because that is he is a rasva and followed by a sayuktakshara. Okay? Priyohignana. प्रियोहिज्ञान नित्योत्तम. Okay? Okay, sir. Jnaninot, that is. Priyohignaninotyartam. ज्ञानिनोत्यर्थम्. Okay. Yes. जयंती नागराजन भगिनी. आं भगिनि. बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति समहात्मा सुदुर्लभः. Very good. Very good. कामैस्तैस्तैर्हृतज्ञानाः प्रपद्यन्तेऽन्यदेवताः तन्तन्नियममास्थाय प्रकृत्या नियता स्वया. कामैस्तैस्तैर्हृत्
कामैस्तैस्तैर्हृतज्ञानाः प्रपद्यन्तेऽन्यदेवताः तन्तन्नियममास्थाय प्रकृत्या नियता स्वया। Yes. धन्यवाद। धन्यवादः। निर्मला नटराजन भगिनी। यो यो यान् यान् तनु भक्तः श्रद्धार्चितुम् इच्छति तस्य तस्याचलं श्रद्धां तमेव विदताम्यहम्। Bhagini, yo yai, first yam is there, no, it becomes yai, like ya plus I you say, yai, then okay. yan. Yan. Okay. Yo yai yan tanum bhaktah shraddhayarchitu michhati. Shraddhaya architu shraddhayarchitum plus ichhati shraddhayarchitum ichhati. Okay. Yo yai yan tanum bhaktah श्रद्धयार्चितुम् इच्छति तस्य तस्याचलं श्रद्धां तस्य तस्याचलां श्रद्धां तामेव विदधाम्यहम्। ओके। तामेव विदधाम्यहम्। सदया श्रद्धया युक्तः तस्याराधनमीहते लभते सततः कामान् मयैव विहितान् हितान्। लभते सतः कामान् सावित्री कृष्णन भगिनी। विहितान् हितान्। धन्यवादः। अन्तवत्तु फलं तेषां तद्भवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि। अव्यक्तौ व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः परं भावमजानन्तः ममाव्ययमनुत्तमम्। Very good, Bhagini. रंजनी रमेश भगिनी। नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढो यन्नाभिजानाति लोको मामजमव्ययम्। वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि मां तु वेद न कश्चन। Very good. पद्मा कृष्णन भगिनी। यस भगिनी। इच्छाद्वेषसमुत्तेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप। येषां त्वन्दगतं पापं येषां त्वन्दगतं पापं जनानां पुण्यकर्मणां ते त्वन्द्वमोहनिर्मुक्ताः भजन्ते मां दृढव्रताः। व्रता ओके। भजन्ते मां दृढव्रताः। सम्यक्। धन्यवादः। थैंक यू।
वीरबाला भगिनी। Yes, Mahoday. जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिलम् साधिभूताधिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः। सम्यक् भगिनि. Very good. Continue. माला Clear. संपत्। No, the Veerbala Bhagini, please end the Adhyaya. sorry. ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः। धन्यवाद। Here, this also becomes Sauvada. Shri Krishna Arjuna Sauvade. Shri Krishna Arjuna Samvade. Yes. Okay. Let me just change the slides. ॐ श्री परमात्मने नमः। अथ 1 minute, Bhagini. Let me share the slides. Yes. माला संपत् भगिनी। Yes. ॐ श्री परमात्मने नमः। अथ अष्टमोऽध्यायः अक्षरब्रह्मयोगः। अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अतिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अतियज्ञः कथं गोत्र तेऽस्मिन् मधुसूदन प्रयाणकाले शतकं ज्ञेयो नियतात्मभिः Dehesmin Madhusudana. देहेऽस्मिन् मधुसूदन। अस्तु भगिनि, धन्यवादः। धन्यवादः। जयंती नागराजन भगिनी। भगिनि। अर्जुन उवाच नेक्स्ट अदुवा भगिनि। ओ फर्स्ट रिपीट रिपीट पण्णनुमा? ओके। No, 1 minute Bhagini. No. I think it has come back. अद्य वदतु। श्री ओके महोदय। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरः विसर्गः कर्म संज्ञितः अधिभूतं क्षरो भावः पुरुषश्चाधिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृतां वरः देहभृतां वरः देहे देहभृतां वर। अस्तु, धन्यवादः। धन्यवादः। निर्मला नटराजन भगिनी। अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरं यत् प्रयाति च मद्भावं याति नास्त्यत्र संशयः। This is F.
Okay. Yap prayati. Okay. Ha. Okay. Shall I chant once Yeah. again? Yeah. Antakale cha mameva smaran mukva kalevaram yaprayati cha matbhavam yati nasyatra samshayah yayyav smaran bhavam त्यजन्ते कलेवरं तन्तमेवैति कौन्तेय सदा तद्भावभावितः त्यजत्यन्ते. यथत्यञ्च. Okay. त्यजत्यन्ते कलेवरम. त्यजन्त्यन्ते. Okay. In the first part there is no nakara. Tyajat. Yante. Okay. Tyajantyante kalevaram. Okay. You're saying tyajantyante. Tyajat. No nakara. Tyajat. First say tyajat. Then yante. Tyajatyante. Okay. हाँ, Okay. अस्तु. Tyajatyante. हाँ, धन्यवादः. Okay. धन्यवाद. सावित्री कृष्णन भगिनी. तस्मात् सर्वेषु कालेषु मामनुस्मर युध्य च मय्यर्पितमनो बुद्धिः मामे वैश्यस्य संशयम् अभ्यासयोगयुक्तेन चेतसा नान्यकागामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन्. रंजनी रमेश भगिनी. कविं पुराणमनुशासितारम् अनोरणीयां मनुस्मरेद्यः सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सतं परं पुरुषमुपैति दिव्यम्. सम्यक् भगिनी. पद्मा कृष्णन भगिनी. Yes, Mahodaya. Both together? No. Yadaksharam. Okay. Yadaksharam vedavido vadanti vishanti yadhyatayo vitaraga yadichanto brahmacharyam charanti tatte padam samgrahena pravakshe सर्वद्वाराणि संयम्य. How is the tune, Maudya? Same? सर्वद्वाराणि संयम्य. सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूर्ध्याधायात्मनः प्राणम् अस्थितो योगधारणाम्. Right? What you have to do is you have to consider moor. After that, dha plus na plus ya, dhnya. Murdhnya dhayatmanah pranam. मूर्ध्याधायात्मनः प्राणम् अस्थितो योगधारणाम्. Right? Just one small clarification I have. Yes, Mahodaya. Asthito it is. It It is should be asthito. asthito. That's what I was thinking. It is asthito. Asthito. Here it is asthito is written. I know. That is what I just that is the reason I wanted to clarify. It is asthito yoga dharana. Okay. Asthito yoga dharanam. Veerpala Bhagini. Yes, Mahodaya.
ओमितेकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिम् अनन्यचेताः सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः। सम्यक् भगिनी, वेरि गुड्। धन्यवाद। माला संपत् भगिनी। ब्रह्म भुवनालोकाः भगिनी पुनरावर्तिनोऽर्जुन मामुपेत्य भगिनी तु 15th श्लोक 15th okay. हाँ मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतम् नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः ब्रह्मभुवनालोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते। वेरी गुड भगिनी। थैंक यू। जयंती नागराजन भगिनी। आं भगिनि। सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रियुगसहस्रान्तां देहोरात्रविदो जनाः अव्यक्ताद्व्यक्तयः सर्वाः प्रभवन्त्यः रागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके। Astu Bhagini. One thing is, when you are seeing Ratri, that is not, it should not be extended. Okay? You make sure, you just keep that in mind. Okay. Third Vada, shall I repeat? No need, Bhagini. It is, I think it is only because while chanting that tune, you came it as Ratri Yuga Sahasranta. Okay. You just keep it in mind, that's all. Yes. Okay. Next. Okay. Ranjani Ramesh Bhagini. No, it's my turn, Sapna Bhagini. I'll give you the turn. No, I didn't. After Jayanti Nagarajan, it's my turn. Okay, fine. Okay, fine. You take it. Okay. भूतग्रामसः एवायं भूत्वा पूत्वा प्रलीयते रातर्यागमे वस्पार्थः प्रपत्यः रागमे प्रभवत्यः रागमे Bhutagramassa evayam. There is one, that Visarga is there, no? Bhutagramaha. That will also become a Sakara. So, Bhutagramassa evayam. Okay. Bhutva praliyate. Ratriya. That tra, half tra, then ya. Ratriya game Vashaf Partha. No Visarga. Vashaf Partha end. Okay. Once again I will chant. भूतग्रामस्य एवायं भूत्वा पूत्वा प्रलीयते रात्र्यागमे वसः पार्थः No Partha, Partha. रात्र्यागमे वसः पार्थः प्रभवत्यः Partha only I'm saying. Yes. Okay. रात्र्यागमे वसः पार्थ प्रभवत्यः रागमे परस्तस्मात्तु भावोऽन्यत् व्यक्तो
व्यक्तो व्यक्तात् सनातनः परस्तस्मात् भवोऽन्योन्यो व्यक्तो व्यक्तात् सनातनः यशः सर्वेषु भूतेषु न नश्यत्सु न विनश्यति नश्यत्सु नश्यत्सु One minute. See, parastasmatu. Okay, that is one word. Then this is a samastapada. Okay, so you have to chant it together. Okay, bhavonyo vyakto vyaktat sanatanha. This avagraha chinnas means all us. So it is bhavaha anyaha vyaktaha vyaktat sanatanaha. That will become bhavonyo vyakto vyaktat sanatanaha. You have to chant it together. Okay. Yassa sarveshu bhuteshu nashyatsu. Nashyatsu na vinashyati. Nashyastu Not nashyastu. There is no sakara before takara. Nashyat. Nashyastu. No, listen to me. Nashyat su. Nashyat su. Nashyatsu. Na vinashyati. Okay. That's all. Okay. Dhanyavadaha. Then shall I chant once again or okay? Practice, Bhagini. You practice, next time you can chant. Okay. Savitri Krishnan Bhagini. आं भगिनि अव्यक्तोऽक्षरयुक्तः तमाहुः परमाङ्गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषः स परः पार्थ भक्त्या लभ्यस्त्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततम्. Very good, Bhagini. Ranjani Ramesh Bhagini. यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ. अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः. Brahma. There also Dvitvam comes. ब्रह्मविदो जनाः. Very good. Padma Krishnan Bhagini. Yes, please. धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनं तत्र चन्द्रमसं ज्योतिः योगी प्राप्य निवर्तते शुक्लकृष्णे गतिहेति जगतः शाश्वते मते एकया यात्यानावृत्तिम् अन्यया वर्तते पुनः. This is gati hyete, not ti. Where? Hete. Okay. Okay. Shukla Krishne gati hete. Right? Yes. Oh, okay. Thank you. Veerpala Bhagini. Sapna Bhagini, I think you shall chant because last time also you were not given the chance. I am chanting it. You take it. Huh? You chant Bhagini. That's okay. Okay, thank you. Naite sriti partha janan yogi muhyati kaschana tasmat sarveshu kaleshu yoga yukto bhavarjuna vedeshu yaggeshu tapassu
खलु which one? This is वेदेषु Trishtup Chandas. यज्ञेषु Yes. तपसु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदौ विदित्वा योगी परं स्थानमुपैति चाद्यम्. I shall finish it also. Yes, please. ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः. सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः. अस्तु, समापयामः. धन्यवाद महोदय. धन्यवादः सर्वेभ्यः. धन्यवादः. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ॐ शान्ति शान्ति शान्तिः. अस्तु, धन्यवादः सर्वेभ्यः. धन्यवादः. धन्यवादः महोदय. धन्यवाद महोदय. धन्यवाद Thank you, सर्वे. thank you, Mahodaya. धन्यवाद महोदय.